मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपात्तमहं वन्दे परमानन्दमाधवम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। इदानीम् अस्मिन् कारकप्रकरणे कारकप्रकरणस्थ विषयान् पठितुं समवेतानां तत्र भवतां समेषां विदुषां छात्राणां पुनरेकवारम् अद्य स्वागतम् अभिनन्दनम्। इदानीम् अस्माभिः शाब्दबोधप्रक्रिया मूलग्रन्थानुसारेण अधीता। पुनः इदानीं तस्मिन्नेव सन्दर्भे शब्दरत्नग्रन्थः गतदिनात् पाठ्यते। सैव पाठः इदानीम् अग्रे सरति। तत्र विषयः आसीत् पश्य मृगो धावति पचति भवति इत्यनयोः एकवाक्यत्वम् अस्माभिः वैयाकरणैः अङ्गीक्रियते। नैयायिकास्तावत् अनयोः एकवाक्यत्वं नाङ्गीकुर्वन्ति। तत्रापि पश्य मृगो धावति इत्यस्य तम इत्यादि पदाध्यारेण साधुत्वं वदन्ति, किन्तु पाककर्तृकभवने पचति भवति इत्यस्य साधुत्वमपि नाङ्गीकुर्वन्ति। किन्तु तत्तद् विशिष्टे अर्थे अस्माभिः वैयाकरणैः पश्य मृगो धावति इत्यस्य पचति भवति इत्यस्य च साधुत्वम् अङ्गीक्रियते एवं स्थितिः। तत्र आख्यातस्थले तिङन्तस्थले भावप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति यास्कवचनं, क्रियाप्रधानमाख्यातम् इति भाष्यवचनञ्च पुरस्कृत्य अस्माभिः तिङन्तस्थले आख्यातस्थले क्रियायाः धात्वर्थस्य विशेष्यत्वम् अङ्गीक्रियते। इयं तत्र स्थितिः। अतएव पश्य मृगो धावति पचति भवति इत्यादि वाक्यानुरोधेन नैयायिकानां यन्मतं प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः तन्मतम् अस्माभिः नादर्तव्यमिति उक्तमासीत्। तत्र न केवलं नैयायिकस्य खण्डनम् अपितु आख्यातस्थले औत्सर्गिकं प्राप्तं यत् प्रत्यार्थप्राधान्यं तस्यापि खण्डनं शब्दरत्ने कृतमस्ति। प्रत्यार्थस्य प्राधान्यं तिङन्तस्थले अङ्गीक्रियताम् आहोस्वित् प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियताम् उभयथापि दोषः वर्तते। यथा भाष्यकृता प्रदीपकृता च द्वितीयायाः आपादनम् अपचत ओदनं देवदत्तं पश्य इत्यत्र कृता वर्तते। प्रत्यार्थस्य प्राधान्यम् अङ्गीक्रियते अथवा प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते, पक्षद्वयेपि द्वितीयायाः आपादनं समानं वर्तते। कथम्? अपचत इत्यत्र धात्वर्थस्य पाकक्रियायाः प्राधान्यं तिरस्कृत्य औत्सर्गिकं प्रत्यार्थस्य कर्तुः यदा प्राधान्यम् अङ्गीक्रियते तदापि तत्र मुख्यः विशेष्यः प्रथमान्तार्थः देवदत्तः भवति। देवदत्तस्य प्रधानीभूतस्य पश्य इत्यत्र दृशिक्रियायां कर्मत्वेन अन्वये कर्मत्ववाचकात् देवदत्त प्रातिपदिकात् द्वितीयायाः आपत्तिः गतदिने दत्ता आसीत्। तर्हि प्रथमान्तार्थस्य प्राधान्यमुच्यताम् आहोस्वित् प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियताम् दूषणं तु समानं। कुतः? प्रथमान्तार्थस्य प्राधान्ये अङ्गीकृते अपचत ओदनं देवदत्तः पश्य इत्यत्र बोधः भवति। कीदृशः बोधः? नैयायिकानां मते तत्र बोधः भवति ओदनकर्मक विक्लित्यनुकूल व्यापारानुकूल भूतकालिक कृत्याश्रयः देवदत्तः। एवञ्च अत्र देवदत्तः प्रधानं वर्तते। तस्य प्रधानीभूतस्य देवदत्तस्य दृशिक्रियायां कर्मत्वेन अन्वये द्वितीयायाः आपत्तिः भवति एव। एवमेव प्रकृत्यर्थापेक्षया तिङन्तस्थले प्रत्यार्थस्य कर्तुः प्राधान्यमुच्यते तदापि तदेव दूषणं। कथं? यदा प्रथमा प्रत्यार्थस्य
कर्तुः प्राधान्यं तदा कीदृशः बोधः उच्यते एकवारं। तदा बोधः भवति ओदनकर्मक विक्लित्तिजनक भूतकालिक व्यापाराश्रयः अपचत इत्यस्य बोधः। पुनः ती प्रत्ययार्थस्य कर्तुः आश्रयस्य अभेदेन प्रथमान्तार्थे देवदत्ते अन्वयः। पुनरेकवारं देवदत्तस्य कर्मत्व संबंधेन पश्य इत्यत्र अर्थात दर्शन क्रियायां तत्र कर्मत्वेन अन्वयः भवति। पुनः पश्य इत्यत्रापि प्रत्यार्थः आश्रयः कर्ता प्रधानं भवति। पुनः त्वम् इत्यस्य अध्याहारे तस्य मुख्यं विशेष्यत्वं समायाति। एवञ्च प्रत्यार्थस्य कर्तुः आख्यातस्थले प्राधान्यम् अंगीक्रियते तदापि अयमेव बोधः भवति। कः बोधः? ओदनकर्मक विक्लित्तिजनक भूतकालिक व्यापाराश्रयाभिन्न देवदत्त कर्मक प्रेरणा विषयीभूत दर्शनाश्रयस्त्वम्। एवं प्रकारेण शाब्दबोधः भवति। कदा? यदा आख्यातस्थले प्रत्यार्थस्य प्राधान्यम् अंगीक्रियते अथवा नैयायिक सम्मतः अस्माभिः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अंगीक्रियते। अत्र उभयोर्मध्ये इयानेव भेदः। नैयायिकानां मते ती प्रत्यार्थः कृतिः, कृतेस्तावत् समवाय संबंधेन प्रथमान्तार्थे अन्वयः भवति, किन्तु देवदत्तस्यैव प्राधान्यं तन्मतेऽपि। यदा प्रत्यार्थः कर्ता अस्माकं मतं तस्य च प्राधान्यं तदा तप्रत्यार्थस्य अर्थात ती प्रत्यार्थस्य कर्तुः अभेदेन देवदत्त पदार्थे अन्वयः, किन्तु प्राधान्यं तु देवदत्तस्यैव। अतः प्रधानीभूतस्य देवदत्तस्य कर्मत्वेन दृशिक्रियायाम् अन्वये सति द्वितीयायाः आपत्तिः समाना वर्तते। प्रत्यार्थस्य कर्तुः प्राधान्यम् अंगीक्रियताम् अथवा प्रत्यार्थः कृतिः इति मतमंगीकृत्य प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अंगीक्रियताम् तत्र द्वितीयायाः आपत्तिः वर्तते एव। किन्तु यदा अस्माभिः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः नाङ्गीक्रियते किंच ती प्रत्यार्थस्य कर्तुः प्राधान्यं नोच्यते तिगन्तस्थले, अपितु तिगन्तस्थले आख्यातस्थले धात्वर्थस्य प्रकृत्यर्थस्य प्राधान्यम् उच्यते, तदा तु मन्मते पश्य इत्यत्र दृशिक्रियायां प्रथमान्तार्थस्य कर्मतया अन्वयो नास्ति, अपितु प्रधानीभूतः यः पचधात्वर्थः विक्लित्यनुकूल व्यापारः तस्य कर्मत्वेन अन्वयः। व्यापारवाचकस्तावत् धातुः तस्य अप्रातिपदिकत्वात् तत्र द्वितीयायाः आपत्तिर्नास्ति इति कृत्वा इदानीम् ओदनम् अपचत् देवदत्तः पश्य इति वाक्यस्वरूपं जायते। अत्र सत्री प्रत्ययः वक्तुं न शक्यते। कुतः? सत्रिस्तावत् अप्रथमा सामानाधिकरणे भवति, किन्तु लटः स्थाने सत्री। अत्र तु भूतकालः विवक्षितः। एतावता तत्र पचन्तं देवदत्तम् इत्यपि भवता वक्तुं न शक्यते। अतएव प्रत्यार्थस्य प्राधान्याङ्गीकारे प्रथमान्तार्थ मुख्य विशेष्यक शाब्दबोधस्य वा अंगीकारे पक्षद्वयेपि अपचत ओदनं देवदत्तं पश्य इति द्वितीया आपादनं संगच्छते भाष्यकारस्य प्रदीपकारस्य कैयटस्य च। तदनुसारेणैव मूले पश्य मृगो धावति इत्यत्रापि द्वितीयायाः आपादनम्। अत्रापि सा एव स्थितिः। यदि अत्र प्रत्यार्थस्य अर्थात धावति इत्यत्र ती प्रत्यार्थस्य कर्तुः प्राधान्यं प्रकृत्यर्थापेक्षया कर्तुः अभेदेन प्रथमान्तार्थे मृगपदार्थे अन्वयः, मृगपदार्थस्य च कर्मतया पश्य इत्यत्र दृशिक्रियायाम् अन्वयः, तदा मृगपदात् द्वितीयायाः आपत्तिः वर्तते एव। अथवा नैयायिक दिशा ती प्रत्यार्थः कृतिः इति मतमंगीकृत्य प्रथमान्तार्थस्य मुख्यं विशेष्यत्वम् अंगीक्रियते, तदापि प्रधानीभूतः मृगपदार्थः कर्मतया पश्य इत्यत्र अर्थात दर्शन क्रियायाम् अन्वेति। एतावता अत्रापि द्वितीयायाः आपत्तिर् स्यात्। तदनुसारेण कथं? यथा अपचत ओदनं देवदत्तम् इत्यत्र द्वितीयायाः अपादनं यया रीत्या भाष्यकृता कैयटेन
कृतं वर्तते तया एव रीत्या पश्य मृगो धावतीत्यत्रापि द्वितीयायाः आपत्तिः स्यात्। एतावता अस्माभिः वैयाकरणैः भवद्भिः नैयायिकैश्च सर्वैरपि पश्य मृगो धावति पचति भवति इत्यादिषु स्थलेषु तत्र दुराग्रहद्वयं त्याज्यं किं किम् औत्सर्गिकं यत् प्रत्यार्थ प्राधान्यं तदपि त्याज्यम् अथ च प्रथमान्तार्थ मुख्य विशेष्यकः अयमपि आग्रहः भवता त्याज्यः। अत्र आख्यातस्थले प्रत्यार्थस्य प्राधान्यं नास्ति अपितु धात्वर्थस्य प्राधान्यं। तदा अपचत ओदनं देवदत्तः पश्य इत्यत्र देवदत्त पदात् पश्य मृगो धावति इत्यत्र मृग पदात् द्वितीयायाः आपत्तिर्नास्ति। कुतः इदानीं मृगकर्तृकं यद्धावनं तद्धावनमेव दृशिक्रियां प्रति कर्म भवति। तदुपस्थापकं पदं धातुपदं तिगन्तपदं वा तत्र द्वितीयायाः योग्यता नास्ति इति कृत्वा पश्य मृगो धावति इति वाक्यस्वरूपं सुरक्षितं भवति, वाक्यस्वरूपं जायते। अन्यथा भवतां मते धावति मृगं पश्य इति अनिष्टं रूपं स्यात्। एतावता मृगशब्दात् द्वितीयावारणाय अस्माभिः सर्वैरपि आख्यातस्थले धात्वर्थ मुख्य विशेष्यकः अथ च तत्र प्रत्यार्थस्य यत् प्राधान्यम् औत्सर्गिकं तस्य त्यागश्च वाच्यः। नो चेत् अपचत ओदनं देवदत्तः पश्य मृगो धावति इत्यादिषु स्थलेषु द्वितीयापत्तिरूपं दूषणम् अस्त्येव। अतएव इदानीं ग्रन्थपङ्क्तिमहं वदामि। तदनुसारेण आह किम आह मृगस्य कर्मत्वे तदनुसारेण आह पश्य मृगो धावतीत्यादौ मृगकर्तृकं गमनं दृशिक्रियायां कर्म प्रधानं दृशिक्रियैव एवं मूले उक्तमासीत्। तत्र तदनुसारेण पश्य मृगो धावतीत्यादौ तु मृगकर्तृकं गमनं दृशिक्रियायां कर्म। अतएव अत्र गमनं कर्म भवति, धावनं कर्म भवति, तदवाचकञ्च धातुपदं, तस्मात् द्वितीयायाः आपत्तिर्नास्ति। अतः अस्माभिः आख्यातस्थले धात्वर्थस्य प्राधान्यम् अंगीकार्यम् अथ च नैयायिक सम्मतः यस्तावत् शाब्दबोधः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः सः शाब्दबोधः अपि तिरस्कर्तव्यः। तत्र मध्ये एका शंका भवति। वदति भो भवता उच्यते प्रथमान्तार्थस्य मुख्यं विशेष्यत्वं यदा अस्माभिः अंगीक्रियते नैयायिक सम्मतः प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः अंगीक्रियते तदा धावन विशिष्टस्य मृगस्य कर्मतया दृशिक्रियायामन्वयात् कर्मत्ववाचकं मृग प्रातिपदिकं तस्मात् द्वितीयायाः आपत्ति स्यात् इति दूषणं वैयाकरणेन दत्तं। सः वदति भो द्वितीयायाः आपत्तिर्नास्ति। कुतः मृगः धावति पश्य अथवा पश्य मृगो धावति इति वाक्यस्वरूपं वर्तते। अत्र तिङन्तं पदद्वयं वर्तते। पश्येति पदं तिङन्तं, धावतीति पदं तिङन्तम्। एवञ्च तिङन्तद्वयस्य अत्र प्रयोगः वर्तते। इदानीं धावति इत्यत्र ति प्रत्ययः कर्तरि वर्तते। कर्ता तावत् मृगपदार्थः। धावति इत्यत्र ति प्रत्ययेन मृगरूपस्य कर्तुः अभिधानात् इदानीं मृगः प्रातिपदिकार्थः। तत्र कर्तृत्वादिकम् उद्भूततया नैव प्रतीयते। उक्ते सति तत्र प्रातिपदिकार्थ संपन्नता आयाति। एवञ्च धावति मृगः इत्यत्र मृग प्रातिपदिकात् प्रातिपदिकार्थमात्रे इदानीं प्रथमा प्राप्ता। यथा रामः गच्छति, रामः इत्यत्र राम पदार्थः कर्ता अस्ति वस्तुतः, किन्तु गच्छति इत्यत्र ति प्रत्ययेन कर्तृत्वस्य अभिधानात् कर्तुः उक्तत्वात् कर्तृत्वम् अनुद्भूतम्। अर्थात् तत्र रामस्य रामत्वेन प्रतीतिः कर्तृत्वेन प्रतीतिर्नास्ति। अतः राम प्रातिपदिकात् प्रातिपदिकार्थमात्रे प्रथमा इत्यंशेन तत्र प्रथमा भवति। अतएव रामः गच्छति इति प्रयोगः। रामः इत्यत्र कर्तरि प्रथमा इति न वाच्यं। कुतः कर्तरि प्रथमा भगवता पाणिनिना
क्वचिदपि न प्रोक्तम्। यद्यपि सामान्य भाषायां संस्कृत प्रशिक्षणे अस्माभिः तत्र तत्र सौकर्य दृष्ट्या उच्यते कर्तरि प्रथमा कथं रामः गच्छति इत्यत्र यथा। वस्तुतः कर्तरि प्रथमा इति शब्दतः कंठरवेण पाणिनिः क्वचिदपि न ब्रवीति, न वा तत्र भाष्यकारः न वा वार्तिककारः। अभीते प्रथमा इति उक्तं, तत्र अभीते नाम यत्किमपि कारकम् अभीतं तत् प्रातिपदिकार्थः भवति, अतः प्रातिपदिकार्थेव प्रथमा। तिङ् समानाधिकरणे प्रथमा इति उक्तं, तत्र तिङ् सामानाधिकरण्यं तिङ्वाच्यत्वं केवलं कर्तुः नास्ति, कर्मणः अपि तिङ्वाच्यत्वम्, अतः कर्तरि प्रथमा इति न, अपि तु रामः गच्छति इत्यत्र ति प्रत्ययेन कर्तुः उक्तत्वात् प्रातिपदिकार्थः भवति, अतः सर्वत्र प्रातिपदिकार्थ मात्रे प्रथमा इति स्थितिर्वर्तते। एवञ्च पश्य मृगो धावति इत्यत्र धावति घटक ति प्रत्ययेन कर्तुर अभिधानमस्ति, अतः मृगः इत्यत्र इदानीं प्रातिपदिकार्थे प्रथमा प्राप्ता। पुनः यदा तस्य मृगस्य कर्मतया दृशि क्रियायाम् अन्वयः क्रियते तदा पश्य इत्यत्र यः प्रत्ययः स कर्तरि वर्तते, कर्ता तावत् युष्मदर्थः स उक्तः तत्र प्रथमा भवति, किन्तु कर्मीभूतः मृगपदार्थः कर्मकारकम् इदानीम् अनुक्तमस्ति। पश्य इत्यत्र यः सिप् प्रत्ययः तेन अनुक्तं तावत् कर्मकारकम्, अतः अनुक्तत्वात् मृगशब्दात् द्वितीया प्राप्नोति। पश्यतु, मृगो धावति एतावन् मात्रमादाय कर्तुः उक्तत्वात् प्रातिपदिकार्थमात्रे प्रथमा। यदा अस्माभिः प्रातिपदिकार्थे प्रथमा क्रियते तदा क्रियायाः अपेक्षा न भवति, स्वार्थमात्रे प्रथमा। किन्तु यदा कर्मणि द्वितीया विधातव्या कर्मत्वं तावत् सनिरूपकं क्रियापेक्षं भवति, अतः पश्यादि क्रियाम् अपेक्षते द्वितीया। अतः द्वितीया बहिर्भूत क्रिया सापेक्ष कर्म निमित्तत्वात् बहिरंगा, प्रातिपदिकार्थ मात्र निमित्तत्वात् प्रथमा अंतरंगा। अतः असिद्धं बहिरंगम अंतरंगे इति परिभाषया अंतरंगत्वात् प्रथमया एव भाव्यं प्रथमा एव स्यात्, कथं भवता इदानीं द्वितीयायाः आपादनं क्रियते। इयं स्थितिः वर्तते। यदि प्रथमान्तार्थस्य मृगस्य दृशि क्रियायां कर्मत्वेन अन्वये अंगीकृतेपि अंतरंगत्वात् प्रातिपदिकार्थमात्रे मृगशब्दात् प्रथमा एव स्यात्। यदा अंतरंगत्वात् प्रथमा जाता पुनः दृशि क्रियायां कर्मत्वस्य भानेपि जात संस्कारो न निवर्तते इति कृत्वा अनन्तरं द्वितीया न भवति। अतः कथं द्वितीयायाः आपादनं दीयते नैयायिक मते इति प्रश्नः समायातः। तदुत्तरम् इदानीम् एकेन शब्देन ददाति। स शब्दः वर्तते, एका परिभाषा वर्तते, तत्र तत्र अस्माभिः सा परिभाषा श्रूयते। का परिभाषा? प्रधान कार्यं सर्वतो बलवत्, प्रधान कार्यं सर्वतो बलवत् भवति। अतः अत्र यद्यपि प्रथमा प्रातिपदिकार्थ मात्रे भवति इति कृत्वा प्रथमा अंतरंगा, बहिर्भूत क्रिया सापेक्ष कर्म निमित्तकत्वात् द्वितीया बहिरंगा अस्ति, किंतु द्वितीया प्रधान कार्यम्। अतः प्रधान कार्यं सर्वतो बलवत्, अर्थात प्रधानं यत् कार्यं भवति तत् कार्यं परापेक्षयापि बलवत् भवति, नित्यापेक्षयापि बलवत् भवति, अंतरंगापेक्षयापि बलवत् भवति। किं वक्तुं शक्यते? अपवादमपि प्रबाध्य प्रधान कार्यं प्रवर्तते। अतः द्वितीया इदानीं प्रधान कार्यं। कथं प्रधान कार्यम् इदं तावत् ज्ञेयम्। इदानीं पश्यतु, तत्र पश्य मृगो धावति इत्यत्र सर्वापेक्षया प्रधानीभूतः पदार्थः दर्शनं वर्तते। अतः दर्शन क्रियायाः प्रधानत्वात् दर्शन क्रियाम् अपेक्ष्य मृगस्य या खलु कर्म संज्ञा ताम संज्ञां निमित्तीकृत्य जायमाना अत्र या वर्तते द्वितीया सापि प्रधान कार्यं प्रधानानुरोधित्वात्। यतोहि शाब्दबोधः यदा क्रियते तस्मिन् शाब्दबोधे सर्वापेक्षया मुख्या विशेष्या दृशि क्रिया भवति। अतः दृशि क्रियानुरोधिनी या संज्ञा वर्तते तत्संज्ञा प्रयुक्तं
यत् कार्यं वर्तते तत् कार्यम् इदानीं प्रधान कार्यं। तर्हि प्रधानीभूता दृशिक्रिया, तां क्रियाम् अपेक्ष्य मृगस्य कर्मसंज्ञा, कर्मसंज्ञा निमित्तभूता या द्वितीया सा द्वितीयापि प्रधान कार्यं भवति। अतः प्रधान कार्यत्वात् अंतरंगां प्रथमां प्रबाध्य अत्र इदानीं द्वितीया एव स्यात्। एवञ्च धावति मृगं पश्य इति अनिष्टं रूपं स्यात्। एतावता अंतरंगत्वात् प्रथमा भविष्यति इति त्वया वक्तुं न शक्यते। अतः अत्र द्वितीयायाः वारणं यदि कर्तव्यं तदा भवता आख्यातस्थले धात्वर्थस्य प्राधान्यम् अंगीकार्यं, न तु प्रत्ययार्थस्य कर्तुः न वा प्रथमान्तार्थ मुख्य विशेषकः शाब्दबोधः त्वया अंगीकार्यः, अपितु आख्यातस्थले प्रत्ययार्थापेक्षया प्रकृत्यर्थस्य धात्वर्थस्य प्राधान्यम् अथ च क्रिया मुख्य विशेषकः शाब्दबोधः अस्माभिः अवश्यम् अंगीकार्यम्। अतएव अपचत ओदनं देवदत्तः पश्य पश्य मृगो धावति इत्यादि सुस्थलेषु द्वितीयायाः आपत्तिर्नास्ति। तदेव वदति इदानीं हरिदीक्षितः। किं वदति? मृगस्य कर्मत्वे प्रधानानुरोधनी द्वितीयैव स्यादिति भावः। यदि मृगस्य दृशिक्रियां प्रति कर्मत्वम् अंगीक्रियते, दृशिक्रियाम् अपेक्ष्य मृगस्य यदि कर्मसंज्ञा, तर्हि इयं कर्मसंज्ञा प्रधान क्रियानुरोधनी। अतः तादृशीं कर्मसंज्ञामादाय प्रवर्तमाना द्वितीया प्रधान कार्यं भवति। अतः अंतरंगत्वात् प्रथमां प्राप्तां प्रबाध्य द्वितीया प्रवर्तते। एतावता अंतरंगत्वात् प्रथमा भविष्यति इति व्यामोह मात्रम् अत्र द्वितीयैव स्यात्। द्वितीयायाः आपादनम् अस्त्येव। पुनः अत्र एका शंका भवति, क्रमः वर्तते, तदहं वदामि। प्रधान कार्यं बलवद् भवति कथं ज्ञायते? तदा उच्यते हेतुमती च इति सूत्रस्थं भाष्यं। तत्र भाष्यम् आगतम्। एकः पक्षः वर्तते, भवता ज्ञायते, विस्तरेण तत्रैव मया पाठ्यते, प्रसंगादि किञ्चित् उच्यते। तत्र एवं स्थितिर्भवति, शत्रवः स्वर्गम् अगच्छन् हरिस्तान् प्रैरयत् इति हरिः शत्रून् स्वर्गम् अगमयत्। अथवा चैत्रः ग्रामं गच्छति मैत्रः तं प्रेरयति इति मैत्रः चैत्रं ग्रामं गमयति। एकं सूत्रं वर्तते कर्म संज्ञा विधायकं गतिबुद्धि प्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणीकर्ता सणौ इति सूत्रं वर्तते। सूत्रस्य अर्थः भवति, तत्र पंचधातवः अत्र परिगणिताः सन्ति, लिखिताः सन्ति। गत्यर्थकः, ज्ञानार्थकः, भक्षणार्थकः, शब्दकर्मकः, अकर्मकश्च। एतेषां धातूनां अण्यन्तावस्थायां यः कर्ता भवति स एव प्रयोज्यकर्ता ण्यन्तावस्थायां ऋचि प्रयोगे सति ण्यन्त धात्वर्थ क्रियां प्रति कर्म संज्ञकः भवति। यथा चैत्रः ग्रामं गच्छति, गच्छति इति प्रयोगः गम धातोः अण्यन्तावस्था, अण्यन्तावस्थाया कर्ता तत्र चैत्रः वर्तते। किंतु यदा गम धातोः ऋच प्रत्ययः क्रियते, गमयति इति रूपं यदा जायते, तदा गम धातोः इयं ण्यन्तावस्था, इदानीं ऋज उत्पन्नः। गम धातोः गत्यर्थकत्वेन तस्मात् ऋचि उत्पन्ने सति ण्यन्त गमी धातु प्रयोज्यः यः संयोगानुकूल व्यापारानुकूल व्यापारः तं प्रति तां क्रियां प्रति अण्यन्तावस्थायाः यः कर्ता चैत्रः, तस्य चैत्रस्य प्रयोज्यकर्तुः ण्यन्तावस्थायां कर्म संज्ञायां द्वितीयायां सत्यां मैत्रः चैत्रं ग्रामं गमयति इति रूपं भवति। अर्थात् अण्यन्तावस्थाया यः कर्ता वर्तते तस्य अण्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायाम् एतेषां धातूनां प्रयोगे कर्म संज्ञा भवति इति सूत्रार्थः भवति सामान्यतः। विशेषेण तत्रैव उच्यते। तत्र एकः प्रश्नः आगतः, तत्र अण्यन्तावस्थायां यस्तावत् प्रयोज्यकर्ता वर्तते तस्य ण्यन्तावस्थायाम्
अनेन सूत्रेण या कर्म संज्ञा विधीयते सा कर्म संज्ञा अपूर्वा अस्ति किम? अथवा कर्तुरीप्सितमं कर्मेति सूत्रेण सिद्धा कर्म संज्ञा वर्तते। अतएव अस्य सूत्रस्य विषये पक्षद्वयम्, विधिपक्षः नियमपक्षः। यदि अण्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्तुरीप्सितमं कर्मेति सूत्रेण कर्म संज्ञायां सिद्धायां गतिबुद्धिसूत्रम् आरब्धं चेत् तदा सिद्धे सति आरभ्यमाणो विधिर् नियमाय कल्पते इति नियमेन अस्य सूत्रस्य नियमत्वं स्यात्, अर्थात् गतिबुद्धिसूत्रं नियमार्थं भवति। यदि अण्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्तुरीप्सितमं कर्मेति सूत्रेण कर्म संज्ञा नैव सिद्धा, तदा तस्य कर्तुः कर्म संज्ञा विधानाय अपूर्वमिदं सूत्रं भवति गतिबुद्धिसूत्रं, तदा इदं सूत्रं विध्यर्थम्। अतः अस्य सूत्रस्य विषये पक्षद्वयं शास्त्रे अर्थात् व्याकरणशास्त्रे राजते। तत्र केचन विधित्ववादिनः केचन नियमत्ववादिनः, तत्र भाष्यानुसारिणः नव्याः सर्वेपि अस्य गतिबुद्धिसूत्रस्य नियमसूत्रत्वं भणन्ति। प्राचीनाः तावत् अस्य सूत्रस्य विधित्वं प्रतिपादयन्ति। किं कारणं तत् किं संक्षेपतः अहं वदामि। एवमस्ति, तत्र पश्यतु, गच्छति इत्यत्र गमधात्वर्थः संयोगानुकूलः व्यापारः, अतः संयोगः फलं तदनुकूलः व्यापारः, द्वौ अर्थौ वर्तेते। संयोग रूपं यत् फलं तदाश्रयः ग्राम पदार्थः, तस्य ग्राम पदार्थस्य कर्तुरिति सूत्रेण कर्म संज्ञा भवति। पुनः संयोगजनकः यः व्यापारः तादृशस्य व्यापारस्य आश्रयः चैत्रः, व्यापाराश्रयत्वात् तस्य कर्तृसंज्ञा। यद्यपि चैत्रः फलाश्रयोऽपि अस्ति, अतः कर्तुः ईदृशे स्थले कर्म संज्ञापि प्राप्ता, किन्तु परया कर्तृसंज्ञया कर्म संज्ञायाः बाधः भवति। अतः चैत्रः ग्रामं गच्छति, ग्राम पदार्थः केवल फलाश्रयः, अतः तस्य कर्म संज्ञा। चैत्र पदार्थः व्यापाराश्रयः अपि अस्ति, फलाश्रयोऽपि अस्ति, अतः कर्तृत्वमपि प्राप्तं कर्मत्वमपि प्राप्तं, किन्तु परत्वात् कर्तृसंज्ञा कर्म संज्ञां बाधते इति कृत्वा चैत्रः ग्रामं गच्छति इति व्यवस्था भवति। ग्रामस्य फलाश्रयत्वात् कर्म संज्ञा, चैत्रस्य व्यापाराश्रयत्वात् कर्तृसंज्ञा। यदा अस्माभिः गमधातोः ऋच प्रत्ययः क्रियते तदा गमि इति स्वरूपम्। अत्र धातुद्वयं वर्तते इति अवधेयं सर्वैः। तत्र ऋजन्तः यः वर्तते तस्य सनाद्यन्ता धातवः इति सूत्रेण धातु संज्ञा, किन्तु ऋच प्रकृतिभूतः यस्तावत् गम शब्दः तस्यापि धातु संज्ञा वर्तते भुवादयो धातवः इति सूत्रेण धातु संज्ञा। एवञ्च गम धातुः एकः स्वतन्त्रः, पुनः गमि इत्यपि धातुः सनाद्यन्तत्वात्। इदानीं किं भवति, यदा अत्र धातुद्वयं तदा पश्यतु, तत्र प्रकृतिभूतः यः गम धातुः, गमधात्वर्थः संयोगानुकूलः व्यापारः, गमी धात्वर्थः इदानीं भवति संयोगानुकूल व्यापारानुकूल व्यापारः। इदानीं तत्र उच्यते नव्यैः स्वयं भाष्यकृता प्रोक्तं, भो इदानीं गतिबुद्धिसूत्रस्य आवश्यकता नास्ति। कुतः? मैत्रः चैत्रं ग्रामं गमयति, अत्र प्रकृत धातुः गमी धातुः, तदुपस्थापितः व्यापारः संयोगानुकूल व्यापारानुकूल व्यापारः, अर्थात मुख्यः व्यापारः प्रेरणा रूपः व्यापारः, प्रयोजकस्य व्यापारः, मैत्रस्य व्यापारः। प्रेरणा रूप व्यापार प्रयोज्यं फलम् अत्र द्वयम्। आदौ एव मया प्रतिपादितं, जन्यत्वं भिन्नं प्रयोज्यत्वं च भिन्नं। जन्यपदस्य तत्रैव प्रयोगः यः साक्षात् उत्पाद्यः भवति, यथा पितुः पुत्रः तस्मात् जन्यः, किन्तु पौत्रः जन्यः न भवति, किन्तु प्रयोज्यः पौत्रोऽपि भवति। जन्यजन्यः प्रयोज्यः भवति, अर्थात् साक्षात् परम्परया वा जन्यत्वं प्रयोज्यत्वम् इति उच्यते। अथ च अपरोऽपि भेदः, जन्य शब्दस्य प्रयोगः अनित्येव केवलं भवति, किन्तु प्रयोज्य शब्दस्य प्रयोगः नित्येपि भवति। यथा घटात्यन्ताभावः नित्यः,
नित्यः अपि पदार्थः प्रयोज्यः भवति, जन्यो न भवति। अतः प्रयोज्यत्वं भिन्नं, जन्यत्वं भिन्नं। यद्यपि प्रयोज्यत्वे जन्यत्वमपि अंतर्भूतं भवति। अर्थात जन्यत्वं तावत् साक्षात् जन्यत्वं, प्रयोज्यत्वं तावत् साक्षात् परंपरया वा जन्यत्वम्, उभयमपि प्रयोज्यम् उच्यते। तर्हि प्रकृते गमिधात्वर्थः संयोगानुकूल व्यापारानुकूल व्यापारः, अर्थात मुख्यः प्रयोजकस्य प्रेरणारूपः व्यापारः। तेन तस्माद् प्रेरणारूप व्यापारात् साक्षात् जन्यं फलं भवति, संयोगानुकूल व्यापार रूपं फलम्। अर्थात प्रयोज्य कर्तुः यः व्यापारः सोऽपि व्यापारः प्रेरणां प्रति फलमेव। यतो हि प्रयोज्यः तदा व्यापारं कुरुते यदा प्रयोजकः प्रेरणां करोति, प्रेरणां ददाति, तदा प्रयोज्ये कर्तरि संयोगानुकूलः व्यापारः समुत्पद्यते। अतः प्रयोज्यस्य कर्तुः यस्तावत् संयोगानुकूल व्यापारः सः व्यापारोऽपि प्रेरणां प्रति फलम्। पुनः यदा प्रयोज्यकर्ता संयोगानुकूल व्यापारं कुरुते तदा तेन व्यापारेण संयोगरूपं फलमुत्पद्यते। पश्यतु इदानीं प्रेरणारूप व्यापारात् साक्षात् जन्यं फलं, संयोगानुकूल व्यापार रूपं फलं। जन्य जन्यात् फलं भवति तावत् संयोग रूपं फलम्। अतः प्रेरणारूप व्यापारस्य प्रयोज्यं फलद्वयम्। एकं तावत् संयोगानुकूल व्यापारः एव फलं, द्वितीयं फलं संयोगात्मकं फलं। तदा किं भवति? अत्र प्रकृत धातुः गवि धातुः तदुपातः प्रधानीभूतः व्यापारः संयोगानुकूल व्यापारानुकूल व्यापारः। तत्प्रयोज्यं फलं संयोगानुकूल व्यापारः अथ च संयोगः। संयोगानुकूल व्यापार फलाश्रयत्वं प्रयोज्य कर्तुः, संयोग रूप फलाश्रयत्वं ग्रामस्य। अतः उभयोः प्रयोज्य कर्तृ ग्राम पदार्थयोः कर्तुरीप्सितमं कर्मेति सूत्रेणैव कर्म संज्ञा सिद्ध्यति। यथा ग्रामस्य कर्म संज्ञा सिद्ध्यति तथैव संयोगानुकूल व्यापार रूप फलाश्रयत्वेन प्रयोज्यस्यापि चैत्रस्य कर्तुः इदानीं कर्म संज्ञा सिद्धा एव। पुनः कर्म संज्ञा विधानाय यत्तावत् सूत्रं भगवता पाणिनिना प्रणीतं गतिबुद्धीति सूत्रं तद् व्यर्थं भवति। व्यर्थं सत् नियमयति। किं नियमयति? तत्र नियमं करोति। किं? ण्यन्तेन आप्यमानस्य कर्तुः कर्म संज्ञा चेत् तर्हि गत्याद्यर्थानामेव नान्येषां धातूनां। यदा ईदृशः नियमः भवति तदा गत्याद्यर्थकाः ये पञ्चधातवः तेषां प्रयोगे एव प्रयोज्यस्य कर्तुः कर्म संज्ञा भवति। अन्येषां पचादिधातूनां प्रयोगे कर्तुरिति सूत्रेण कर्म संज्ञा प्राप्ता, किंतु कर्म संज्ञा नियमेन व्यावर्त्यते। अतः तत्र प्रयोज्यस्य कर्तुः ण्यन्तावस्थायां कर्तृसंज्ञा एव भवति, कर्म संज्ञा न भवति। यथा मैत्रः चैत्रेण तण्डुलं पाचयति एवं प्रयोगः भवति। अयं पक्षः नियमवादिनां। विधिवादिनः अत्र किं वदन्ति तदपि अवगन्तव्यं। तदनन्तरं ज्ञायते प्रधान कार्यं सर्वतो बलवत्। विधित्वम् अस्य सूत्रस्य ये अङ्गीकुर्वन्ति ते वदन्ति मैत्रः चैत्रं ग्रामं गमयति। अत्र प्रयोज्यस्य कर्तुः चैत्रस्य कर्तुरीप्सितमं कर्मेति सूत्रेण कर्म संज्ञा यदि सिद्ध्यति तदा सिद्धायां कर्म संज्ञायाम् आरब्धं गतिबुद्धि सूत्रं व्यर्थं सत् नियमार्थकं स्यात्, किंतु तदेव न भवति। कर्तुरीप्सितमं कर्मेति सूत्रेण यद्यपि प्रयोज्यस्य कर्तुः कर्म संज्ञा प्राप्ता, किंतु तस्याः कर्म संज्ञायाः बाधः भवति। केन बाधः? स्वतन्त्रः कर्ता इति सूत्रेण। इदानीम् इदं भवद्भिः सर्वैरवधेयम्। इदानीं विवादः वर्तते द्वयोः सूत्रयोः। कर्तुरीप्सितमं कर्मेति सूत्रं, स्वतन्त्रः कर्ता इत्यनयोः सूत्रयोर्मध्ये युद्धं चलति। तस्मिन् युद्धे कर्तुरीप्सितमं कर्मेति सूत्रं यदि विजयी भवति तदा कर्तुरिति सूत्रेणैव कर्म संज्ञायां सिद्धायां गतिबुद्धि सूत्रं व्यर्थं सत् नियमार्थकं भवति। किंतु तयोर्युद्धे स्वतन्त्रः कर्ता इति सूत्रं
यदि प्रबलं कर्तृसंज्ञा प्रबला तदा कर्तुरिति सूत्रेण प्रयोज्यस्य कर्तुः कर्मसंज्ञा न सिद्ध्यति अपितु स्वतन्त्रः कर्ता इति सूत्रेण कर्तृसंज्ञा प्राप्ता तस्याः कर्तृसंज्ञायाः बाधनाय गतिबुद्धिसूत्रम् आवश्यकं व्यर्थं न भवति एतावता नियमार्थकत्वं नास्ति अपितु बाधकबाधनार्थम् अर्थात् पूर्वं कर्तुरिति सूत्रेण कर्मसंज्ञा प्राप्ता तां प्रबाध्य स्वतन्त्रः कर्ता इति सूत्रेण कर्तृसंज्ञा प्राप्ता तां कर्तृसंज्ञां प्रबाध्य पुनः प्रयोज्यस्य कर्तुः कर्मसंज्ञा विधानाय गतिबुद्धिसूत्रं विध्यर्थं न तु नियमार्थम् इति प्राचीनाः वदन्ति। इदानीम् उभयोः सूत्रयोः युद्धं वयं पश्यामः तत्र कस्य बलवत्वम् इत्यपि पश्यामः। कयोर्मध्ये पूर्वं विवादः कर्तुरीप्सितमं कर्मेति स्वतन्त्रः कर्ता। इदानीं पश्यतु मैत्रः चैत्रं ग्रामं गमयति गमयति इत्यत्र धातुद्वयम् एकस्तावत् शुद्धः गम धातुः द्वितीयस्तावत् सनाद्यन्तः गमी धातुः तत्र गम धातुना प्राधान्येन संयोगानुकूल व्यापारः एव उच्यते अत्र संदेहो नास्ति किन्तु गमी धातुना यदा संयोगानुकूल व्यापारानुकूल प्रेरणारूपः व्यापारः उच्यते तदा तस्यां प्रेरणायाम् अनुकूलत्व संबंधेन गमधात्वर्थः संयोगानुकूलः व्यापारः विशेषणं भवति। अतः अत्र इदानीं किं वदन्ति प्राचीनाः भो यदा गमीति धातुः अंगीक्रियते तदा तु कर्म संज्ञा प्राप्ता प्रयोज्यस्य कर्तुः कर्तुरीप्सितमम् इति सूत्रेण इति सत्यं किन्तु अत्र गम इत्यपि धातुः यदा गम धातुः गृह्यते तदा गम धात्वर्थं प्रति संयोगानुकूल व्यापारः एव प्रधानं भवति अर्थात गम धात्वर्थः संयोगानुकूल व्यापारः तस्मिन् प्रधानीभूतः अर्थः संयोगानुकूल व्यापार एव तदाश्रयत्वात् अत्र प्रयोज्यस्य कर्तुः स्वातन्त्र्यं वर्तते कर्तृसंज्ञा प्राप्ता स्वतन्त्रः कर्ता इति सूत्रेण किन्तु यदा गमी इति धात्वर्थः अंगीक्रियते तदा किं भवति गमी इति धातुः तदर्थः संयोगानुकूल व्यापारानुकूल व्यापारः प्रेरणा तादृश प्रेरणा प्रयोज्यं फलद्वयम् संयोगानुकूल व्यापारः अपि फलं संयोगः अपि फलं संयोगाश्रयत्वेन ग्रामस्य कर्म संज्ञा प्राप्ता संयोगानुकूल व्यापाराश्रयत्वेन प्रयोज्यस्य कर्तुः कर्म संज्ञा कर्तुरिति सूत्रेण इव प्राप्ता इति सत्यं किन्तु यदा केवलं गम धातु गृह्यते तदर्थ व्यापारस्य प्राधान्यात् गम धात्वर्थ संयोगानुकूल व्यापाराश्रयत्वेन स्वतन्त्रः कर्ता इति सूत्रेण कर्तृसंज्ञापि प्राप्ता। अस्यां स्थितौ इदं विचारणीयं कर्तृसंज्ञा प्रबला अथवा गमी धात्वर्थमादाय प्रवर्तमाना कर्म संज्ञा प्रबला तदा प्राचीनाः वदन्ति विधित्ववादिनः परत्वात् उपजीव्यत्वात् अंतरंगत्वाच्च कर्तृसंज्ञा प्रबला। हेतुत्रयं तैः दत्तं परत्वम् अर्थात् कर्तुरीप्सितमं कर्मेति सूत्रापेक्षया स्वतन्त्रः कर्ता इति परं वर्तते अतः परत्वात् विप्रतिषेधे परम कार्यमिति परिभाषया कर्तुरीप्सितमं कर्मेति सूत्रेण प्राप्तां कर्म संज्ञां स्वतन्त्रः कर्ता इति सूत्रेण विधीयमाना कर्तृसंज्ञा बाधते कथं परत्वात् एकः हेतुः अंतरंगत्वात् इदमपि उच्यते कुतः इदानीं कर्तृसंज्ञा तु प्रकृतिभूतः यः गम धातुः तदर्थः यस्तावत् संयोगानुकूल व्यापारः तावन् मात्र सापेक्षा कर्तृसंज्ञा वर्तते किन्तु कर्म संज्ञा तावत् गमी धात्वर्थः यः ण्यन्त धात्वर्थः संयोगानुकूल व्यापारानुकूल व्यापारः तादृशीं प्रेरणाम् आदाय कर्म संज्ञा प्राप्ता अतः अधिक पदार्थापेक्षत्वात् इदानीं बहिरंगा भवति अत्र कर्म संज्ञा कर्तृसंज्ञा तु गम धात्वर्थ संयोगानुकूल व्यापार मात्र सापेक्षत्वात् इदानीं तत्र अंतरंगा अस्ति अतः परत्वात् अंतरंगत्वात् कर्म संज्ञां प्रबाध्य स्वतन्त्रः कर्ता इति सूत्रेण कर्तृसंज्ञा एव प्राप्नोति। पुनः एकः हेतुः यद्यपि प्राचीनैः प्रदीयते किन्तु स हेतुः अनावश्यकः ते वदन्ति उपजीव्यत्वात् उपजीव्यमपि अस्ति कर्तृसंज्ञा कर्म संज्ञायाम् एतस्य व्याख्यानद्वयं टीकायाम् उपलभ्यते। एकं व्याख्यानम् इदमस्ति कर्तुरीप्सितमं कर्मेति सूत्रेण तदा एव कर्म संज्ञा विधातुं शक्यते यदा कर्तृसंज्ञा भवति कुतः कर्तुः ईप्सिततमस्य कर्म संज्ञा भवति अतः कर्म संज्ञायां
कर्तुः अपेक्षा वर्तते, अतः कर्तृसंज्ञा कर्मसंज्ञायाम् उपजीव्या वर्तते। एकम् इदं व्याख्यानं। द्वितीयं व्याख्यानम् इदं दीयते, कर्मसंज्ञा तदा प्राप्नोति यदा हेतुमति चैति सूत्रेण ऋज भवति, अतः ऋजर्थ व्यापारं प्रेरणाम आदाय कर्मसंज्ञा प्राप्ता। ऋच प्रत्ययः कदा भवति? यदा हेतुनिष्ठः व्यापारः वक्तव्यः। हेतुसंज्ञा कस्य? तत्प्रयोजकः हेतुः, अर्थात् तत् नाम कर्तुः। कर्तुः प्रयोजकस्य हेतुसंज्ञा, पुनः हेतुनिष्ठा यः व्यापारः, तं व्यापारं वक्तुं ऋच प्रत्ययः, पुनः ऋचि उत्पन्ने सति ऋजन्तेन प्रतीयमानः यः व्यापारः संयोगानुकूल व्यापारानुकूल व्यापारः, तं व्यापारम् आदाय कर्मसंज्ञा। एवं कर्तृसंज्ञायाः व्याख्याभेदेन कर्मसंज्ञायाम् उपजीव्यत्वं प्रतिपादयन्ति प्राचीनाः, किन्तु नेदं युक्तं टीकायां प्रतिपादितं। कर्मसंज्ञायां कर्तृसंज्ञायाः उपजीव्यत्वं क्वापि नास्ति। कुतः? कर्तुरीप्सितमं कर्मेति सूत्रे कर्तृपदं नैव कर्तृसंज्ञक परम्, अपितु प्रकृतधातुपात् प्रधानीभूत स्वतन्त्रस्य उपलक्षणं कर्तृपदं, कर्तृसंज्ञक परं कर्तृपदं नास्ति। एवमेव तत्प्रयोजक हेतुश्च इत्यत्रापि तत्पदेन यस्तावत् कर्ता परामृश्यते तत्रापि कर्ता नैव कर्तृसंज्ञकः, अपितु प्रकृतधातुपात् प्रधानीभूत व्यापाराश्रय रूप स्वतन्त्रः एव कर्ता तत्रापि उच्यते। अतः कर्मसंज्ञायां कर्तृसंज्ञायाः उपजीव्यत्वं न केनापि अंगीकृतं, किन्तु परत्वम् उपजीव्यत्वं कारणद्वयं वर्तते। अतः कारणद्वयेन कर्तुरीप्सितमं कर्मेति सूत्रेण तत्र प्राप्तायाः कर्मसंज्ञायाः परत्वात् उपजीव्यत्वात् स्वतन्त्रः कर्ता इति सूत्रेण कर्तृसंज्ञा भवति। कर्तृसंज्ञायां सत्यायां तत्र गतिबुद्धिसूत्रं व्यर्थं नास्ति, अपितु तद्बाधनाय पुनः गतिबुद्धिसूत्रम् एवं रूपेण विध्यर्थकं तन्मते भवति। किन्तु भाष्यकृता उक्तं नैव, यद्यपि परत्वात् अंतरंगत्वात् अत्र कर्तृसंज्ञा प्राप्ता, किन्तु प्रधानानुरोधिनी अत्र कर्मसंज्ञा। अतः तस्याः प्राबल्यं कथं प्रधानानुरोधिनी तदा तत्र प्रतिपादितं। तत्र एवमस्ति, गमधात्वर्थः यस्तावत् संयोगानुकूलः व्यापारः सः शाब्दबोधे अप्रधानीभूतः। शाब्दबोधे मुख्या विशेष्यता तावत् कस्य भवति? प्रेरणा रूपस्य व्यापारस्य। अतः शाब्दं प्राधान्यं तत्र प्रेरणा रूपे व्यापारे वर्तते इति कृत्वा शाब्दं प्राधान्यम् आदाय प्रेरणा रूपः व्यापारः प्रधानं, तदनुरोधिनी या कर्मसंज्ञा वर्तते सा कर्मसंज्ञा प्रधानं, प्रधान कार्यञ्च बलवत्। एतावता स्वतन्त्रः कर्ता इति सूत्रेण परत्वात् अंतरंगत्वात् प्राप्ता या खलु कर्तृसंज्ञा, तां कर्तृसंज्ञां प्रबाध्य कर्तुरीप्सितमं कर्मेति सूत्रेण अत्र कर्मसंज्ञा सिद्ध्यति। अतः कर्मसंज्ञायां सिद्धायाम् इदानीं गतिबुद्धिसूत्रं व्यर्थं सत् नियमयति। किं नियमयति? ण्यन्तेन आप्यमानस्य कर्तुः कर्मसंज्ञा चेत्रहि गत्याद्यर्थानामेव न तु पचादीनां योगे, एवं रूपेण नियमस्वरूपं भवति। अत्र अस्मात् भाष्यात् इदमेव आयाति यत् प्रधान कार्यम् अंतरंगापेक्षयापि परापेक्षयापि परबलं भवति। यदि प्रधान कार्यस्य प्राबल्यम् अस्माभिः नांगीक्रियते तदा गतिबुद्धिसूत्रस्य हेतुमति चैति सूत्रे यन्नियमत्वं भगवता प्रतिपादितं तद्भाष्यम् असंगतं स्यात्। तस्य भाष्यस्य तदा एव संगतिर्भवति यदा प्रधान कार्यस्य सर्वापेक्षया बलवत्वम् अस्माभिः अंगीक्रियते। अतः प्रकृतेपि पश्य मृगो धावति, धावति पदमादाय प्रात्पदिकार्थमात्रे मृग शब्दात् अंतरंगत्वात् यद्यपि प्रथमा प्राप्ता, किंतु प्रधानीभूता या दृशी क्रिया तां क्रियामादाय या कर्म संज्ञा तादृश कर्म संज्ञा निमित्तत्वात् द्वितीया प्रधान कार्यं भवति। अतः अत्र द्वितीयायाः आपत्ति स्यादेव। एतत् सर्वं मनसि कृत्य अत्र मूलकृता भट्टोजी दीक्षितेन शब्दरत्न कर्त्रा हरिदीक्षितेन द्वितीयायाः आपादनं दत्तं वर्तते। प्रसंगात् एकः विषयः उच्यते। तत्र मैत्रः चैत्रं ग्रामं गमयति इत्यत्र गमि धात्वर्थस्य संयोगानुकूल व्यापारानुकूल व्यापारस्य प्राधान्यम् अंगीक्रियते। शाब्दबोधे तस्य मुख्य विशेष्यत्वात् इयं स्थितिः वर्तते। किन्तु इयं स्थितिः प्राचां नये संगच्छते। नव्यानां नये तु किं भवति? कर्तृप्रत्ययस्थले व्यापारस्य प्राधान्यं, कर्मप्रत्ययस्थले फलस्य प्राधान्यं। यदा ण्यन्ते
कर्मणि प्रयोगः क्रियते तस्मिन् स्थले तत्र प्रेरणा रूपस्य व्यापारस्य प्राधान्यं न विमते नास्ति, अपितु प्रकृतिभूतः यः धातु तदर्थः यः व्यापारः यस्तावत् प्रेरणां प्रति फलं तस्य प्राधान्यं भवति। अतः इदानीं कर्तृप्रत्ययस्थले प्रेरणायाः प्राधान्यं, कर्मप्रत्ययस्थले प्रकृत्यर्थधात्वर्थस्य प्राधान्यं, तर्हि उभयोः प्राधान्यं समानमेव। कथं प्राधान्यम् उच्यते? तदा ते वदन्ति यद्यपि एकं शाब्दं प्राधान्यं कर्तृप्रत्ययस्थलमादाय प्रेरणारूपस्य व्यापारस्य, कर्मप्रत्ययस्थलमादाय धात्वर्थस्य अर्थात् प्रकृतिभूत धात्वर्थस्य संयोगानुकूल व्यापारस्य प्राधान्यं वर्तते इति सत्यं, किन्तु आर्थमपि किञ्चित् किञ्चित् प्राधान्यमस्ति। शाब्दं प्राधान्यं कर्मप्रत्ययस्थलमादाय प्रकृतिधात्वर्थे एकं वर्तते, कर्तृप्रत्ययस्थलमादाय शाब्द प्राधान्यं प्रेरणारूपे व्यापारे, किन्तु उद्देश्यत्वरूपम् आर्थं प्राधान्यं धात्वर्थे फले। यतो हि प्रयोज्यः कर्ता संयोगानुकूल व्यापारं कुर्यात् इति समुद्दिश्य प्रेरकः प्रेरणां ददाति, अतः प्रेरणायाः उद्देश्यं तत्र फलमेव भवति। लोकेपि तत्र साधनस्य प्राधान्यं नास्ति, उद्देश्यस्य प्राधान्यम्। अतः उद्देश्यत्वरूपम् अर्थप्राधान्यं गमधात्वर्थे संयोगानुकूल व्यापारे न तु प्रेरणायाम्। अतः इदानीं प्राधान्यद्वयं प्रकृत्यर्थे एव आगतं, कर्म प्रत्ययस्थलमादाय शाब्दं प्राधान्यम्, उद्देश्यत्वरूपम् अर्थप्राधान्यम्। अत्र तु केवलम् एकमेव प्राधान्यं कर्तृप्रत्ययस्थलमादाय शाब्दं प्राधान्यमिति उच्यते, शङ्का, किन्तु तथा नास्ति। वस्तुतः प्रेरणारूपे व्यापारे प्राधान्यत्रयं, कर्तृप्रत्ययस्थलमादाय शाब्दप्राधान्यं तु अस्त्येव, पुनः जनकत्वरूपं लौकिकं प्राधान्यं। यदा पितृपुत्रौ उभौ भवतः तयोर्मध्ये जनकस्य पितुः लोके प्राधान्यम् उच्यते, अतः प्रेरणारूपः व्यापारः जनकः अनुकूलः, अतः जनकत्वरूपं लौकिकं प्राधान्यमपि तत्रैव। इदानीम् उभौ समानौ वर्तेते, किन्तु एकम् अतिरिक्तमपि प्राधान्यं प्रेरणारूपे व्यापारे वर्तते। किं तावत् प्राधान्यम्? अन्यानधीनत्वं। तत्र प्रयोज्यस्य व्यापारः प्रेरणाधीनः भवति, किन्तु प्रेरणारूपः व्यापारः कस्यचित् अधीनः नास्ति। अतः अन्यानधीनत्वं, जनकत्वं, कर्तृप्रत्ययम् आदाय शाब्दप्राधान्यञ्च एतत्त्रयं तत्र ण्यन्तधात्वर्थे संयोगानुकूल व्यापारानुकूल व्यापारे वर्तते। एतावता प्राधान्यत्रयस्य सत्वात् प्रेरणारूपः व्यापारः प्रधानं। तदनुरोधी कर्तुरीप्सितमं कर्मेति सूत्रेण प्राप्ता कर्म संज्ञा प्रधान कार्यम्। अतः परत्वात् अंतरंगत्वात् उपजीव्यत्वाच्च प्राप्तायाः कर्तृसंज्ञायाः बाधनं कृत्वा कर्तुरीति सूत्रेण कर्म संज्ञायां सिद्धायां यत्तावदारब्धं भगवता पाणिनिना गतिबुद्धिसूत्रं तद्व्यर्थं सद् नियमयति इति हेतुमति चेति सूत्रे भगवता पतञ्जलिना प्रतिपादितम्। एतावता इदमेव समायाति प्रधान कार्यं यद् भवति तत्कार्यं परापेक्षया, अंतरंगापेक्षया, नित्यापेक्षया, अपवादापेक्षया, सर्वापेक्षयापि प्रबलं भवति इति गीयते। लोकेपि यथा राज्ञः कश्चन मंत्री वर्तते, स मंत्री कस्मिंश्चित् काल विशेषे स्वीयं कार्यं कर्तुं प्रवृत्तः, तन्मध्येव राज्ञः यदि आदेशः आगच्छति तदा सः मंत्री देशस्य आरक्षी सर्वं स्वकीयं पुत्रं स्त्रीं वा परित्यज्य सद्यः एव इदानीं तत्र युद्धार्थं वा राज्ञः कार्यं कर्तुं तत्र गच्छति, सर्वं स्वकीयम् अंतरंगं सर्वविधं कार्यं परित्यज्य। लोकेपि एवमेव भवति, अतः प्रधान कार्यं बलवत् इति सिद्ध्यति। इदानीं मूलस्य व्याख्यानं करोति। तत्र यथा रामः अस्थाल्यां तण्डुलं पचति इत्यत्र पचति इत्यत्र पाकक्रियायाम् अनेकानि सुबन्तानि तत्तद्रूपेण विशेषणानि भवन्ति। तथैव तिगन्तमपि तिगन्तस्य विशेषणं भवति इति हरिणा प्रोक्तमासीत्। मूले एकं पद्यमागतं, पद्यमासीत् सुबन्तं हि यथानेकं तिगन्तस्य विशेषणं तिगन्तमप्याहुस्तिगन्तस्य विशेषणम् इति। तत्र मूले लिखितमासीत् उक्तञ्च, केन उक्तम् इति नैव लिखितमासीत्, तदेव पूरयति। उक्तञ्च केन, कर्तुः आकाङ्क्षायां हरिणा इति शेषः, अर्थात् तत्र उक्तञ्च इयं या पंक्तिः मूलपङ्क्तिर्वर्तते तत्र हरिणा इति तृतीयान्तं पदं योजनीयं।
तदा वाक्यस्य संपूर्णता भवति। अर्थात उक्तञ्च हरिणा एवं वाक्य स्वरूपम। किमुक्तम? सुबंतम ही यथा अनेकम तिगंतस्य विशेषणम तथा तिगंतमप्याहुः तिगंतस्य विशेषणम। तदेव वदति शब्दरत्ने उक्तञ्च इति हरिणा इति शेषः। अवगतमेव? इदानीम् एका शंका जाता, तत्र हरिपद्यात् इदं भाति अनेकानि सुबन्तानि तिगन्तपदस्य विशेषणानि भवन्ति, तथैव तिगन्तपदं तिगन्तपदस्य विशेषणं भवति। किन्तु मया पुनः पुनः उक्तं शब्दः शब्दस्य विशेषणं विशेष्यो वा न भवति। यथा राज्ञः पुरुषः इत्यत्र राज्ञः इति षष्ठ्यन्तं पदं नैव स्वामी, पुरुषः इति प्रथमान्तं पदं नैव सेवकः। अतः द्वयोः पदयोः परस्परं तत्र स्वस्वामी भावः नास्ति। देवदत्तस्य पुत्रः देवदत्तस्य इति यत् षष्ठ्यन्तं पदं तत्पदं पुत्र इति प्रथमान्तस्य पदस्य जनकं न भवति। अर्थात संबंधः विशेष्य विशेषण भावः पदयोर्नास्ति, अपितु पदार्थयोस्तावत् संबंधः। राज्ञः पुरुषः इत्यत्र राज्ञः इति षष्ठ्यन्तेन पदेन गम्यमानः यः राजपदार्थः, पुरुषः इति प्रथमान्तेन पदेन प्रतीयमानः यः पुरुष पदार्थः, तयोस्तावत् स्वस्वामी भाव संबंधः। अथवा देवदत्तस्य पुत्रः इत्यत्र पदार्थयोः जन्यजनक भाव संबंधः। ग्रामं गच्छति इत्यत्र ग्राम पदार्थ गम धात्वर्थ धात्वर्थयोः क्रियाकर्म भाव संबंधः, न तु ग्रामम् इति द्वितीयान्तं पदं कर्म, न वा गच्छति इति क्रिया गम इति क्रिया, अपितु क्रियावाचकं धातुपदं, न तु स्वयमेव क्रिया। किन्तु शब्दार्थयोस्तादात्म्यम् इति अंगीकृत्य ग्रामम् इति कर्मकारकम् अस्माभिः सर्वैः गीयते उच्यते। वस्तुतः एवं स्थितिर्नास्ति। अतः पदं पदं प्रति विशेषणं नास्ति इति कृत्वा अत्र हरिकारिकायाः तात्पर्यं वेनक्ति हरिदीक्षितः वदति। एवं अभिप्रायः। कः अभिप्रायः? तिगंत सुबंत शब्देन तदर्थ क्रियादिः। अर्थात हरिकारिकायां तिगंत शब्देन तत्र किं ग्राह्यं? तिगंतार्थः क्रिया, सुबंतार्थः कारकम् एवं रूपेण तत्र अर्थः ग्राह्यः, न तु शब्दस्य शब्दं प्रति विशेषणत्वं। तदेव वदति तिगंत सुबंत शब्देन तदर्थ क्रियादिः। तत्र पूर्वं तिगन्तम् इति पदं, तत्र तिगंत पदार्थः तावत् क्रिया, सुबंत पदार्थः क्रिया न भवति, तत्र तु कारकम्, अतएव आदिपदं दत्तं। तदर्थ क्रियादिः तिगंत सुबंत पदेन ग्राह्यम्। पचिक्रिया भवति इत्यर्थः इति अस्पष्टं भुवादि सूत्रे भाष्ये। यथा तत्र तिगंतं तिगंतस्य विशेषणम्, अर्थात तिगंतार्थः क्रिया तिगंतार्थ क्रियां प्रति विशेषणं भवति। कुत्र? यथा पचति भवति। पचति इत्यत्र एक कर्तृका या पाकक्रिया, तस्याः पाकक्रियायाः कर्तृत्वं भवनक्रियायां प्रोक्तं वर्तते भुवादि सूत्रे भगवता भाष्यकृता। तत्र पच्यादि क्रियाः भवतिक्रियायां कर्तृयो भवन्ति इति भाष्यकृता तत्र भणितं वर्तते। अतः यथा अनेकं सुबन्तं तिगन्तस्य विशेषणं भवति, तदवत् तिगन्तमपि अर्थात पचति इत्यपि तिगन्तानां तिगन्तार्थः पाकक्रिया तिगन्तार्थं प्रति भवति इति तिगन्तार्थ भवनं प्रति कर्तृत्वादि रूपेण विशेषणं भवति। अतएव पचति भवति इत्यस्मात् पाककर्तृकं भवनम् अथवा पाककर्तृक सत्ता इत्यर्थस्य अवबोधः शाब्दबोधः जायते। पचिक्रिया भवति इत्यर्थः इति स्पष्टं भुवादि सूत्रे भाष्ये। इदानीं किं खण्डितम् अस्माभिः? प्रत्ययार्थ मुख्य विशेष्यकः आख्यात स्थले वैयाकरणैः शाब्दबोधः निराकृतः, किंच नैयायिक सम्मतः प्रथमान्तार्थ मुख्य विशेष्यक शाब्दबोधोऽपि खण्डितः बहुभिः युक्तिभिः वैयाकरणैः। किन्तु एकं वाक्यं समापतति, वेदवाक्यं तत्र वर्तते। तत्र तु एवं भाति प्रत्ययार्थस्यैव प्राधान्यं प्रतीयते, न तु तत्र क्रियायाः प्राधान्यं। तात्पर्यं प्रत्ययार्थस्य कर्तुः प्राधान्येन प्रतीतव्येव अस्य वाक्यस्य संगतिर्भवति। यथा वाक्यं वर्तते यो अश्वमेधेन यजते स ब्रह्महत्यां तरति। यः सः इति वर्तते, यत् तदोर् नित्य संबंधः। अत्र स्वरस्तः अर्थ प्रतीतिर्भवति। कीदृशः अर्थः प्रतीयते अत्र? तदा अत्र शंका कर्त्रा उच्यते
संकितुरयम् अभिप्रायः भो अत्र एवं प्रतीतिरस्ति। का प्रतीतिः? अश्वमेधेति यागस्य नाम एवञ्च अश्वमेध यागकर्ता यः सः ब्रह्महत्या कर्मक तरणकर्ता। अर्थात एवं प्रतीतिर्भवति अश्वमेध याग कर्तृभिन्नः यः तदभिन्नः सः कः ब्रह्महत्या कर्मक तरणकर्ता। अत्र तु यदर्थस्य तदर्थस्य प्राधान्यं प्रतीयते अथवा तप्रत्यार्थस्य कर्तुः यदा प्राधान्यं तदा एव अस्य वाक्यस्य संगतिः स्वरस्तः ज्ञायते। तदा वैयाकरणा वदन्ति भो अत्रापि अस्माभिः एवं विधः शाब्दबोधः नाङ्गीक्रियते। अयं बोधः पाष्टिकः बोधः मानसबोधः वक्तुं शक्यते। शाब्दबोधः कथमस्ति इदानीम् उच्यते। किं वदन्ति ते? यत् कर्तृक अश्वमेध यागक्रिया तत्कर्तृका ब्रह्महत्या कर्मक तरणक्रिया। अर्थात अत्र उभयत्रापि क्रियाया एव प्राधान्यम् उच्यते। एवञ्च शाब्दबोधः भवति यत् कर्तृका अश्वमेध यागक्रिया तत्कर्तृका ब्रह्महत्या कर्मक तरणक्रिया। अत्र उभयत्र क्रियाया एव प्राधान्यं न तु प्रथमान्तार्थस्य प्रत्यार्थस्य वा प्राधान्यम्। इदानीं तदा वदति भो एवं करणे तत्र एवं न भाति यः यागकर्ता स एव ब्रह्महत्या कर्मक तरणकर्ता उभयोः अभेदस्तु न प्रतीयते। तदा वदति प्रतीयते। कथं प्रतीयते? शब्दतः न प्रतीयते, पश्चात् जायमानः मानसबोधः। कुतः? यत्तदोः नित्यसम्बन्धः भवति। अतः प्रकृतवाक्ये यस्तावत् यत्कर्तृका यागक्रिया तत्कर्तृका एव ब्रह्महत्या कर्मक तरणक्रिया भवति। पश्चात् यत्तदोः नित्यसम्बन्धसत्वात् तत्र एकस्यैव तत्र उभयत्र क्रियायां कर्तृत्वं प्रतीयते। अर्थात यः पदार्थः यः वर्तते स एव चैत्रः मैत्रो वा तत्पदार्थोऽपि भवति, किन्तु इयं प्रतीतिः मानसः बोधः न तु शाब्दबोधः इति वैयाकरणाः वदन्ति। तदा अत्र एकः महान् दोषः समापतति। यदि एवमस्ति यथा अत्र भवता उच्यते यत् कर्तृका अश्वमेध यागक्रिया तत्कर्तृका ब्रह्महत्या कर्मक तरणक्रिया तर्हि पचति भवति इत्यत्रापि सा एव रीतिः कथं न भवति? अत्रापि अत्र बोधः क्रियते पाककर्तृकं भवनं। भवनक्रियायां पाकक्रियायाः कर्तृत्वं भवता उच्यते। अस्माद् वाक्यादपि एवमेव बोधः जायतां यत् कर्तृका पाकक्रिया तत्कर्तृका भवनक्रिया। कथं न बोधः अङ्गीक्रियते? तदा वैयाकरणाः वदन्ति तत्र तु तादृशबोधाङ्गीकारे मानमस्ति, गमकमस्ति। किं गमकं? यत्तत्पदयोः प्रयोगः पचति भवति इत्यत्र यत्तत्पदयोः प्रयोगः नास्ति इति कृत्वा अत्र साक्षात् पाकक्रियायाः एव भवनक्रियायां कर्तृत्वम् अस्माभिः उच्यते। किञ्च अन्यदपि अत्र उच्यते भो एवं शाब्दबोधकरणे यत् कर्तृक पाकक्रिया तत्कर्तृका सत्ता इति उच्यमाने पाककर्तुः वर्तमानकाले सत्ता अस्ति इत्येव प्रतीयते। तत्प्रतीतये अस्य आवश्यकता एव नास्ति। पचति इत्यत्र प्रयुज्यमानः लट्लकारः ज वर्तते, तेनैव लट्लकारेण पाककर्तुः वर्तमानसत्ता प्रोक्ता। एतावता पाककर्तुः वर्तमानसत्तावबोधाय ईदृशस्य वाक्यस्य आवश्यकता नास्ति। एतावता भवनक्रियायां साक्षात् पाकक्रियायाः कर्तृत्वं प्रतिपादनीयं चेत् तदा एव इदं वाक्यं पचति भवति इति वक्तव्यम् इति अत्र वैयाकरणानां भाष्यानुयायिनाम् अभिप्रायः वर्तते। अस्तु, कालः अत्रैव समाप्यते। भवतां सर्वेषां कृते एका सूचना अत्रैव दीयते। तत्र 22 दिनाङ्के अस्मिन्नेव मासे करपात्रश्रीचरणानां प्राकट्यमहोत्सवः अस्माभिः इदानीं सम्मान्यते। तस्मिन्नेव प्रसङ्गे श्वः 1 एका संस्कृतभाषणप्रतियोगिता भवति। तस्यां प्रतियोगितायाम् आन्लैन् अन्तर्जालमाध्यमेन सर्वेषां छात्राणां भागः भवितुमर्हति। तत्र पुरस्कारराशिः नेट् द्वारा भवतां कोशे प्रेष्यते।
अतः सर्वेपि राष्ट्रीय संस्कृत संस्थानस्य अन्ये ये संस्कृत विश्वविद्यालयाः सन्ति तेषां सर्वेषां विश्वविद्यालयानां छात्राः अस्माभिः सोसूच्यन्ते भवन्तः श्वः 1 तत्र जूम माध्यमेन सम्पर्कं कुर्वन्तु। तत्र भवतां कृते इदानीं विदेशेपि ये सन्ति अन्येषु देशेषु तेषां कृतेपि सर्वेषाम् अवसरः तत्र भागं ग्रहीतुम् अर्हन्ति सर्वेपि तत्र विद्वांसः छात्राः। भवतां कृते फेसबुक मध्ये मया विषयः पूर्वमेव सूचितः वर्तते। तत्र वैदिक दिनचर्या कोरोना विषयः वर्तते। वैदिक दिनचर्या एवं कोरोना स्वामीचरणानां करपात्रिवर्याणां परिप्रेक्ष्ये अयं विषयः प्रदत्तः वर्तते। तं विषयं समधिकृत्य सर्वेपि छात्राः भागं गृह्णन्तु। भवतां सर्वेषां कृते अवसरः दीयते। पुनश्च भवतां पुरस्कारराशिः अन्तर्जालमाध्यमेन भवतां कोशे प्रेष्यते इति तत्रत्यानां श्रीचरणानाम् आदेशः आसीत्। अतः भवतां सर्वेषां कृते इयमस्माकं सूचना। अतः दिनमिदं भवतां सर्वेषां कृते मङ्गलं भूयात् इति प्रार्थयमानः भगवन्तं विश्वनाथम् अत्रैव अहं विरमामि। अस्तु।